सिद्धिलक्ष्मी नमोस्तुते। सिद्धिलक्ष्मी नमोस्तुते। सिद्धिलक्ष्मी नमोस्तुते। ध्यानम् ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूलपद्मचक्रगदाधरम् पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेत् बालकुमारिकाम्। मूलस्तोत्रम् ओंकारं लक्ष्मीरूपं तु विष्णुं हृदयमव्ययम् विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीदैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजप्रकाशिनीं देवी वरदां शुभकारिणीं ब्राह्मी च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम् अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभम् तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपं व्यवस्थितम् ओंकारं परमानन्दं सदैव सुखसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। प्रथमं त्र्यम्बका गौरी द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा।